चतुर्थः सर्गः लङ्कायां परिभ्रमणम्। स निर्जित्य पुरीं श्रेष्ठां लङ्कां तां कामरूपिणीं विक्रमेण महातेज हनुमान् कपिसत्तमः निशिलङ्कां महासत्त्वो विवेश कपिकुञ्जरः अद्वारेण महाबाहु प्राकारम् अभिबुप्लुवे प्रविश्य नगरीं लङ्कां कपिराजहितङ्करः चक्रेत पादं सव्यं च शत्रूणां सतो मूर्धनि प्रविष्टः सत्त्वसम्पन्नो निशाय मारुतात्मजः स महापथमास्थाय मुक्तपुष्पविराजितं ततस्तुतां पुरीं रम्यां लङ्काम् अभिययौ कपिः हसितोत्कृष्टनिनदैस्तूर्य घोषपुरस्सरैः वज्राङ्कुशनिकाशैश्च वज्रजालविभूषितैः गृहमेधैः पुरीरम्या बभासेद्यौरिवाम्बुदैः रजज्वालपुरीलङ्का रक्षोगणगृहैः शुभैः सिताभ्रसदृशैश्चित्रैः पद्मस्वस्तिकसंस्थितैः वर्धमानगृहैश्चापि सर्वतः सुविभूषिता गृहमुख्यैः पुरी भूयो बभासेद्यौरिवाम्बुदैः तां चित्रमाल्याभरणां कविराजहितङ्करः राघवार्तं चरन् श्रीमान् ददर्श च ननन्द च भवनात् भवनं गच्छन् ददर्श पवनात्मजः विविधाकृतिरूपाणि भवनानि ततस्ततः शुश्राव मधुरं गीतं त्रिस्थानस्वरभूषितं स्त्रीणां मदसमृद्धानां दिविचात्सरसामिव शुश्राव काञ्चीनिनदम् नूपुराणां च निस्वनं सोपाननिनदांश्चैव भवनेषु महात्मनाम् आस्फोटितनिनादांश्च श्वेलितांश्च ततस्ततः शुश्राव जपतां तत्र मन्त्रान् रक्षो गृहेषु वै स्वाध्यायनिरतांश्चैव यातुधानान् ददर्श सः रावणस्तव संयुक्तान् गर्जतो राक्षसानपि राजमार्गं समावृत्य स्थितं रक्षो बलं महत् ददर्श मध्यमे गुल्मे रावणस्य चरान् बहून् दीक्षितान् जटिलान् मुण्डान् गोअजनाम्बरवाससः दुर्भमुष्टिप्रहरणा नग्निकुण्डायुधास्तत् दीक्षितान् जटिलान् मुण्डान् गोअजिनाम्बरवाससः दुर्भमुष्टिप्रहरणान् अग्निकुण्डायुधांस्तथा कूटमुद्गरपाणींश्च दण्डायुधधरानपि एकाक्षानेककर्णांश्च लम्बोदरपयोदरान् करालान् भुग्नवक्त्रांश्च विकटान् वामनांस्तथा धन्विनः खड्गिनश्चैव शतघ्नीमुसलायुधान् परिगोत्तमहस्तांश्च वचित्रकवचोज्ज्वलान् नातिस्थूलान् नातिकृशान् नातिदीर्घातिह्रस्वकान् अतिगौरान् नातिकृष्णान् नातिकुब्जान् न वामनान् विरूपान् बहुरूपांश्च सुरूपांश्च सुवर्चसः पताकाध्वजिनश्चैव ददर्श विविधायुधान् शक्तिवृक्षायुधांश्चैव पट्टिशासनिधारिणः क्षेपणीपाशहस्तांश्च ददर्श स महाकपिः स्रग्विणस्त्वनुलिप्तांश्च वराभरणभूषितान् नानावेशसमायुक्तान् यथा स्वैरगतान् बहून् तीक्ष्णशूलधरांश्चैव वज्रिणश्च महाबलान् शतसाहस्रमव्यग्रम् आरक्षं मध्यमं कपिः रक्षोऽधिपतिनिर्दिष्टं रदशान्तः पुराग्रतः स तदा तद्गृहं दृष्ट्वा महाहाटकतोरणं राक्षसेन्द्रस्य विख्यातम् अद्रिमूर्ध्नि प्रतिष्ठितम् पुण्डरीकावतंसाभिः परिघाभिः समावृतम् प्राकारव्रतमत्यन्तं ददर्श स महाकपिः त्रिविष्टपनिभं दिव्यं दिव्यनादविनादितं वाजिहेषितसङ्घुष्टं नादितं भूषणैस्तदा
रथैर्यानैर्विमानैश्च तथा गजहयैः शुभैः वारणैश्च चतुर्दन्तैः श्वेताभ्रनिचयोपमैः भूषितं रुचिरद्वारं मत्तैश्च मृगपक्षिभिः रक्षितं सुमहावीर्यैर्यातुधानैः सहस्रशः राक्षसाधिपतेर्गुप्तम् आविवेश महाकविः स हेमजाम्बूनद चक्रवालं महार्घम् उक्तामणिभूषितान्तं परार्घ्य कालागरु चन्दनाक्तं स रावणान्तः पुरम् आविवेश इति श्रीमद् रामायणे सुन्दरकाण्डे चतुर्थः सर्गः।